अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संसदः वर्तमान वित्तसत्रस्य त्रिदिनात्मिकं विशेषकार्याचरणम् अद्य प्रभृति समारभते। लोकसभायाम् अद्य उपस्थापितानि भवेयुः संविधानसंशोधनविधेयकानि। परिसीमनविधेयकसन्निभानि अपि सन्ति महत्त्वपूर्णानि विधेयकानि तत्र। प्रधानमंत्री नरेंद्र मोदी अथ ऑस्ट्रिया संघीय चांसलर इति पदासीनः डॉक्टर क्रिश्चियन स्टॉकर इत्येषः अद्य सम्मिलिताम्। अनेकेषु महत्त्वपूर्णेषु प्रकरणेषु समाचरिता स्यात् चर्चा। तावत् भारत ऑस्ट्रिया सहभागितायाः इतोपि संवर्धनस्य अस्ति आशा। तमिलनाडु पश्चिम बंगाल राज्ययोः विधानसभा निर्वाचनात् प्राक् प्रचारः चरमं स्पृशति। सकलैः अपि दलैः प्रचारे प्रयत्यते सर्वात्मना। तावत् राज्ये अनेके प्रचारकाः कुर्युः अद्य निर्वाचनप्रचारम्। पश्चिमैष्या संघर्षमध्ये संयुक्त राज्य अमेरिका देशेन ईरान देशमालक्ष्य तैलोद्योगे प्रवर्तिताः इतोपि दृढाः प्रतिबन्धाः। 30 दिनेभ्यः प्रदत्ता सहायता नैव स्यात् अग्रेसारिता। तावत् वैश्विक तैलापूर्तिमूल्येषु प्रभावः सम्भवः। अपि च भारतीय शतरंज इत्येतस्याः प्रतियोगितायाः इतिहासे संयुक्तः जातः एकः अन्यः अपि स्वर्णिमाध्यायः। आर वैशाली विजितवती फिडे महिला कैंडिडेट्स टूर्नामेंट इत्येतां प्रतियोगितां। तावत् एतदधिमानार्जनक्रमे संवृत्ता प्रथमा भारतीया महिला क्रीडिका। साम्प्रतं वार्ताः विस्तरेण। संसदः वर्तमान वित्तसत्रस्य त्रिदिनात्मकं विशेषकार्याचरणम् अद्य प्रभृति समारभते। अत्रान्तरे केन्द्रप्रशासनं लोकसभायाः कार्याचरणे महिलारक्षणपरिसीमनसम्बद्धानि 3 विधेयकानि सदनसमक्षम् उपस्थापयेत्। अत्र महिलारक्षणं शीघ्रं प्रवर्तयितुं तत्र महत्त्वपूर्णं संविधानसंशोधनविधेयकम् अस्ति। एतस्मिन् विधेयकेन लोकसभायाम् अथ राज्यानां विधानसभासु महिलाभ्यः भूयोपि आरक्षणप्रदानाय प्रावधानं करिष्यते। प्रशासनेन तावत् प्रस्तावितविधेयके लोकसभायाम् आहत्य 850 आसनानां परामर्शः प्रदत्तः अस्ति। एतदर्थं प्रधानमन्त्री नरेंद्र मोदी देशस्य नारीशक्तिं पत्रं विलिख्य एतस्मिन् ऐतिहासिके पदक्रमे समर्थनाय निवेदितवान् अस्ति। प्रधानमंत्री नरेंद्र मोदी अथ ऑस्ट्रिया संघीय चांसलर इति पदासीनः डॉक्टर क्रिश्चियन स्टॉकर इत्येषः अद्य सम्मिलिताम्। अत्रान्तरे अनेकेषु महत्त्वपूर्णेषु प्रकरणेषु चर्चा समाचरिता स्यात्। तावत् भारत ऑस्ट्रेलिया सहभागितायाः इतोपि संवर्धनस्य आशा अस्ति। तत्रैव प्रधानमन्त्री नरेंद्र मोदी गतदिने तमिलनाडुराज्यस्य नागरकोइल स्थले भव्यं मार्गप्रचारं कृतवान्। जनाः तत्र प्रधानमन्त्रिणः उत्साहोमङ्गपुष्पवर्षाभिः च समं स्वागतं कृतम्। अत्रान्तरे प्रधानमन्त्री तत्र बाबासाहेब भीमराव अम्बेडकर वर्याय श्रद्धाञ्जलिम् अपि समर्पितवान्। अवधेयं यत् तमिलनाडुराज्ये आयोजयिष्यमाणाय विधानसभा निर्वाचनाय राजनीतिकगतिविधयः सजवं तत्र समाचर्यमाणाः सन्ति। अत्र क्रमे एप्रिल मासस्य 23 दिनाङ्के तत्र राज्ये 34,200 विधानसभासनेभ्यः मतदानानि आयोजितानि भवेयुः।
तत्रैव प्रधानमन्त्री नरेन्द्र मोदी गतदिने एव कर्णाटकराज्यस्य माण्ड्यास्थले आदिचुञ्चनगिरिस्थिते कालभैरवेश्वर मन्दिरे पूजाम् अनुष्ठितवान्। अत्रान्तरे प्रधानमन्त्री मोदी श्री आदिचुञ्चनगिरि महासंस्थानस्य 170तमाय पीठाधीश्वराय श्री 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 बालगंगाधरनाथ महास्वामिवर्याय समर्पितस्य श्री गुरुभैरवैक्य मन्दिरस्य लोकार्पणमपि कृतवान्। श्री गुरुभैरवैक्य मन्दिरं श्री आदिचुञ्चनगिरि महासंस्थान मठस्य 170तमस्य पीठाधीश्वर पूज्य सत्पुरुषस्य श्री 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 डॉक्टर बाबा बालगंगाधरनाथ महास्वामिवर्यस्य स्मृतिं प्रति समर्पितं स्मारकमस्ति। अवधेयं यत् पारंपरिक द्रविड़ वास्तुकला शैल्यां निर्मितस्य एतस्य मन्दिरस्य स्थापना सत्पुरुषस्य जीवनं रिक्थं च प्रति श्रद्धाञ्जलिस्वरूपेण कृतङ्गता अस्ति। एतत् मन्दिरं न केवलं श्रद्धाकेन्द्रम् अपितु आगामि वंशक्रमेभ्यः प्रेरणायाः स्रोतः अपि अस्ति। तत्रैव कार्यक्रमं सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी कथितवान् यत् श्री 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 डॉक्टर बालगंगाधरनाथ महास्वामिवर्यः समाजसेवां प्रति निजजीवनं समर्पितवान्। असौ अनेकानि शैक्षणिकसंस्थानानि अथ स्वास्थ्यसुविधानि अपि स्थापितवान्। तदीयः दृढविश्वासः आसीत् यत् समाजसेवा एव सर्वोच्च पूजा अस्ति। तदीयाः सन्देशाः जातिपन्थक्षेत्रसीमाः उल्लङ्घ्य लक्षशः जनान् प्रेरितवन्तः। प्रधानमन्त्री कथितवान् यत् महास्वामिवर्यः करुणायाः प्रतिमूर्तिः आसीत्। तदीयाः प्रेरणाः न केवलं मानवानां हिताय प्रत्युत सकलेभ्यः अपि जीवेभ्यः तत्र हिताय सन्ति। हम सभी जानते हैं महास्वामी जी करुणा की प्रतिमूर्ति थे। उनकी करुणा केवल मनुष्यों तक सीमित नहीं थी, वो सभी जीवों तक फैली हुई थी। पीकॉक्स की रक्षा के लिए उन्होंने जो सामाजिक आंदोलन खड़ा किया वो इसका उदाहरण है। ये केवल पर्यावरण संरक्षण का काम नहीं है, ये हमारी सांस्कृतिक चेतना से भी जुड़ा हुआ है, क्योंकि पीकॉक हमारे देश का राष्ट्रीय पक्षी है और भगवान सुब्रमण्य का वाहन भी है। तत्र हि प्रधानमन्त्री नरेन्द्र मोदी अथ पूर्व प्रधानमन्त्री एच.डी. देवेगौड़ा इत्येषः सम्मिल्य सौन्दर्यलहरी इत्येतस्य पुस्तकस्य अथ शिवमहिम्न स्तोत्रं नामकस्य पुस्तकस्य विमोचनमपि कृतवन्तौ। प्रधानमन्त्री मोदी मठस्य नवसिद्धान्तेभ्यः प्रेरितः भूत्वा देशवासिनः नवसङ्कल्पानाम् अनुकरणाय आह्वानं कृतवान्। एतेषु सङ्कल्पेषु जलसंरक्षण, स्वच्छता, स्थानीयोत्पादानां संवर्धनं, प्राकृतिककृषिकार्याणि, स्वास्थ्य, योग, पर्यटन, निर्धनतोन्मूलन सन्निभाः विषयाः समाहिताः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी स्वीये सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् कर्णाटकस्य माण्ड्या जनपदे स्थिते आदिचुञ्चनगिरीत्याख्ये महासंस्थानमठे श्री गुरुभैरवैक्य मन्दिरम् उद्घाटितवान्। एतत् पवित्रं स्थलम् अस्माकं देशस्य शाश्वताध्यात्मिकधारायाः सेवायाः अथ ज्ञानस्य शाश्वतपरम्पराः प्रति श्रद्धाञ्जलिरूपेण प्रतिष्ठितम् अस्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गतदिने अखिल भारतीय आयुर्विज्ञान संस्थानस्य द्वितीये दीक्षान्त समारोहे सम्मिलिता अभवत्। समारोहे असौ कथितवती यत् देशस्य बालिकाः बालकाः च विकसितभारतस्य स्वप्नं साक्षात्कर्तुं कार्यं करिष्यन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः कथितवती यत् देशवासिनां सुष्ठु स्वास्थ्यं देशस्य प्रगतिदिशि तथैव महत्त्वपूर्णमस्ति यथा व्यक्तिगतकल्याणम्।
देशवासिनः स्वस्थाः तिष्ठन्तु अथ समस्तशक्त्या राष्ट्रनिर्माणे स्वीयं योगदानं प्रददतु। एतदर्थं गते दशके भारतप्रशासनेन अनेके महत्त्वपूर्णाः पदक्रमाः उत्थापिताः सन्ति। तमिलनाडु पश्चिमबंगालराज्ययोः आगामि विधानसभा निर्वाचनात् प्राक् तत्र प्रचारः चरमं स्पृशति। एतस्मिन् प्रचारक्रमे सकलैः अपि दलैः तत्र प्रचारे सर्वात्मना प्रयत्यते। तावत् राज्ये अनेके प्रचारकाः अद्य निर्वाचनप्रचारं समाचरिष्यन्ति इत्यवधेयम्। निर्वाचनप्रचारक्रमे पश्चिमबंगाले विधानसभा निर्वाचनमभिलक्ष्य सकलानि अपि राजनीतिकदलानि सन्ति संलग्नानि। एतस्मिन् क्रमे केन्द्रीय गृहमन्त्री अथ भाजपा इत्येतस्य दलस्य वरिष्ठः नेता अमितशाहः गतदिने जलपाईगुड़ीति स्थले प्रचारं कृतवान्। केन्द्रीय गृहमन्त्री उक्तवान् यत् भवन्तः कमलचिह्नं चिन्वन्तु, राज्ये सुशासनव्यवस्थां वयं समानेष्यामः। असौ उक्तवान् यत् कदाचित् जलपाईगुड़ीति स्थलं पर्यटनार्थं प्रसिद्धमासीत्, परं साम्प्रतं स्थितिः परिवर्तिता। जनता एप्रिल मासस्य 23 दिनाङ्के प्रत्युत्तरं प्रदास्यति। विधिव्यवस्थामुद्दिश्य कठोरपदक्रमाः उत्थापयिष्यन्ते। तत्रैव केन्द्रीय वित्तमन्त्रिपदासीना अथ भारतीय जनता पार्टी इत्येतस्य दलस्य वरिष्ठनेत्री निर्मला सीतारमणः अपि पश्चिमबंगालस्य कालनास्थले एकां जनसभां सम्बोधितवती। असौ पश्चिमबंगालस्य आर्थिकस्थितौ निवेशाजीविकावसरेषु नैयून्यम् आलक्ष्य चिन्तां प्रकटितवती। एतदर्थं शासनारूढं टीएमसी इति प्रशासनम् उत्तरदायित्वेन कथितवती। निर्मला सीतारमणः उक्तवती यत् राज्ये टीएमसी इत्येतस्य शासनस्य नीतीनां कारणेन श्रमिकाः अपेक्षितं लाभं नैव प्राप्नुवन्ति, आजीविकावसराः अपि नैव सन्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः जापान द्वारा आयोजिते एशिया जीरो एमिशन कम्युनिटी एजेक प्लस इत्याख्ये उपवेशने सहभागितां कृतवान्, यत्र ऊर्जापणेषु आपूर्तिशृङ्खलायाम् अवरोधनमुद्दिश्य चर्चा समाचरितं गता। असौ उक्तवान् यत् भारतं सामुद्रिकमार्गतः सुरक्षितम् अथ विनावरोधं पारगमनं प्रति स्वीयां प्रतिबद्धतां प्रकटीकरोति। अत्रान्तरे विदेशमन्त्री स्पष्टं कथितवान् यत् व्यापारगतेषु जलपोतेषु आक्रमणं कथमपि स्वीकार्यं नैव अस्ति। अवधेयं यत् एशिया जीरो एमिशन कम्युनिटी एजेक प्लस इत्येषः जापान, भारत, इंडोनेशिया, मलेशिया सन्निभान् एशियावर्ति देशान् समेत्य संयुक्तराज्य अमेरिका, ऑस्ट्रेलिया सदृशानां देशानां समूहः अस्ति, यो हि स्वच्छोर्जा संवर्धन पुरस्सरं कार्बन इत्येतस्य उत्सर्जनं न्यूनीकर्तुम् अथ नेट जीरो इत्येतत् परं लक्ष्यं प्राप्तुं कार्यं करोति। पश्चिमैशिया संघर्षमध्ये संयुक्तराज्य अमेरिका देशेन ईरान देशमालक्ष्य तैलोद्योगे प्रवर्तिताः तत्र इतोपि दृढाः प्रतिबन्धाः। एतत्क्रमे 30 दिनेभ्यः तत्र सहायता नैव स्यात् अग्रे सारिता। एषा हि सहायता पूर्वमेव प्रदत्ता अस्ति। वैश्विकतैलापूर्तिमूल्येषु एतेन प्रभावेण तत्र सम्भवः प्रभावः भवितुम् अर्हति। क्रीडावार्तायां भारतीय शतरंज इत्येतस्याः प्रतियोगितायाः इतिहासे संयुक्तः जातः एकः अन्यः अपि स्वर्णिमाध्यायः। एतस्यां प्रतियोगितायां आर वैशाली तत्र फिडे महिला कैंडिडेट्स टूर्नामेंट इत्येतां प्रतियोगितां विजितवती। तावत् एतदधिमानार्जनक्रमे एषा आर वैशाली तत्र प्रथमा भारतीय महिला क्रीडिका संवृत्ता। एतेन सहैव वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।